ॐ श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणोऽपि विजयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिप्रकरणस्य प्रथमं पादं पठन्तः स्मः। अस्य प्रथमस्य पादस्य दशमः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः अभूत्। अस्मिन् दशमे पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितं गन् गम्यद्योः इति। तत्र गम अपि च अदधातोः गन् इति प्रत्ययः भवति। गङ्गा अद्गः पुरोडाशः इति रूपद्वयं साधितं। ततः छापूखडिभ्यः कित् इति सूत्रं पठितं। तत्र छाधातोः पूधातोः खड्धातोः च गन् प्रत्ययः भवति, स च कित् भवति। छागः पूगः खड्गः इमानि उदाहरणानि साधितानि। प्रकृते बाहुल्कात् षिट् अनादरे गन् सत्त्वाभावश्च षिड्गः तरलः नाम षिड्ग इति रूपमपि साधितं बाहुलकात्। तत्र माघकाव्यस्य उदाहरणमपि दत्तं। ततः भ्रियः किन्नुट् च इति अग्रिमं सूत्रम् अस्माभिः पठितं। बृहधातोः गन् प्रत्ययः भवति, सः कित् भवति, अपि च प्रत्ययस्य नुडागमः भवति। भृङ्गाः, भृङ्ग इति शब्दः साधितः। भृङ्गाः षिड्गालिधूम्याटः धूम्याटः इति तस्य पर्यायशब्दाः युक्ताः। ततः शृणोतेर्ह्रस्वश्च इति सूत्रं पठितं। श्रुधातोः गन् प्रत्ययः भवति, सः किद्वद् भवति, तस्य नुडागमः भवति, धातोः च ह्रस्वः भवति, शृङ्गम् इति रूपं साधितं। ततः गणशकुनम् इति सूत्रं पठितं। तत्र शकुन्यर्थे अर्थात् पक्षिण्यर्थे पक्ष्यर्थे गम्यमाने श्रुधातोः गणप्रत्ययः भवति तस्य, अपि च तस्य नुडागमः अपि भवति। शारङ्गः इति रूपम् अस्माभिः साधितं। ततश्च मुदिग्रोर्गग्गौ इति सूत्रं पठितं। मुदधातोः गृ इति धातोः च गक् अपि च ग इति प्रत्ययद्वयं क्रमशः भवति। मुद्गः गर्गः इति रूपद्वयं साधितं। ततः अण्डन् प्रत्ययविधायकं सूत्रम् अण्डन् कृसृ भृ वृञः इति सूत्रं पठितम्। अत्र कृ इत्यादिभ्यः धातुभ्यः अण्डन् इति प्रत्ययः भवति। करण्डः सरण्डः भरण्डः वरण्डः इत्यादीनि रूपाणि तत्र साधितानि। येषाम् अर्थचिन्तनमपि कृतं। ततः शूद्रभसोदिः इति सूत्रं पठितं। शूद्रभसेभ्यः धातुभ्यः अदि इति प्रत्ययः भवति। शरत् इति रूपं साधितं। ततः दरत् भसत् इति त्रीणि रूपाणि अत्र अस्माभिः साधितानि। तदनन्तरं दृणातेः शुघ्रस्वश्च इति सूत्रं पठितं। दृधातोः अधिप्रत्ययः भवति, धातोः शुगागमश्च भवति इति सूत्रस्य अर्थः पठितः। दृशत् इति रूपं साधितं। ततः त्यजितनियज्जिभ्यो डित् इति अग्रिमं सूत्रम् अस्माभिः पठितं। त्यज तन यज एभ्यः धातुभ्यः अधिप्रत्ययः भवति, अपि च डितपदभावोऽपि अत्र भवति। त्यद् तद् यद् एते इमानि उदाहरणानि अत्र अस्माभिः साधितानि। ततः एते स्तुट् च इति सूत्रं पठितम्। इणधातोः अधिप्रत्ययः भवति, अपि च तस्य तुडागमः भवति, एतद् इति सिद्ध्यति। ततः सर्ते रटिः इति अग्रिमं सूत्रं पठितं। सृधातोः अटिप्रत्ययः भवति, सर्ट् इति रूपं साधितं। ततः अत्र उक्तं यत् वेदभाष्ये तु याभिः कृशानम् इति मन्त्रे सर्ड्भ्यो मधुमक्षिकाभ्यः व्याख्यातम् इति तत्र पठितम्। तदनन्तरं लङ्घेर्नलोपश्च इति सूत्रं पठितं। लङ्घधातोः अटिप्रत्ययः भवति, धातोः नकारस्य लोपश्च भवति इति तस्य अर्थः दृष्टः। ततः
लघट् इति रूपं साधितं वायुः इति अर्थे। ततः पारयते रजिः इति सूत्रं पठितं। पारि इति णन्तात् धातोः अजिति प्रत्ययः भवति। तत्र पारक् इति रूपं साधितं सुवर्णम् इति अर्थः भवति। ततः प्रथेः कृतसम्प्रसारणं च इति सूत्रं पठितं। प्रथधातोः अजिप्रत्ययः भवति, तस्य कित्वं भवति, किद्वद्भावः च भवति, अपि च धातोः सम्प्रसारणं भवति, पृथक् इति रूपं तत्र साधितं। ततः भियः शुघ्रस्वश्च इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र भीधातोः अजिप्रत्ययः भवति, धातोः शुगागमः भवति, ह्रस्वश्च भवति, भिषक् इति रूपं तत्र साधितं। ततः युष्यसिभ्यां मदिक् इति अग्रिमं सूत्रं पठितं। युष इति सौत्रात् धातोः, तत्र युष अपि च अस् इति आभ्यां धातुभ्यां मदिक् इति प्रत्ययः भवति। युष अत्र सौत्रः धातुः भवति। युष्मद् अस्मद् इति मूलप्रातिपदिकमत्र सिद्धं भवति। तत्र प्रथमाविभक्तेः एकवचने त्वम् अहमिति एकमेकं रूपं दत्तं, तत्तु तत्र अस्माभिः पूर्वं शब्दाधिकारे साधितं। ततः अर्तिस्तु सुः सृधृक्षि क्षुभाया वा पदि यक्षिणीभ्योस् मन् इति सूत्रं पठितं। तत्र ऋ स्तु सु इत्यादिभ्यः धातुभ्यः मन् प्रत्ययः भवति। तत्र क्रमशः अस्माभिः अर्मः, स्तोमः, सोमः, होमः, सर्मः, धर्मः, क्षेमं, क्षोमं, क्षौमं, भामः, यामः, वामः, पद्मं, यक्ष्मः, नेमः इत्यादीनि उदाहरणानि अत्र साधितानि। ततः जहातेः सन्वदालोपश्च इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र हा धातोः मन् प्रत्ययः भवति, अपि च प्रत्ययस्य सन्वद्भावः भवति, धातोः आकारस्य लोपश्च भवति। जिह्मः कुटिलमन्दयोः, जिह्म इति प्रयोगः तत्र कुटिलार्थे मन्दार्थे च साधितः। ततः ओम् इत्येतस्य पदस्य साधनाय अग्रिमं सूत्रं पठितम् अवतेष्टिलोपश्च इति। तत्र अव धातोः रक्षणार्थकात् अवधातोः मन् प्रत्ययः भवति, अपि च प्रत्ययस्य टेः लोपः भवति। ततः प्रकृते ज्वरद्वर इत्यादिना ऊठ् भवति। उभयोः नाम अकारस्य वकारस्य च स्थाने पृथक् पृथक् ऊठ् चेत् सवर्णदीर्घः भवति, उभयोः स्थाने ऊठ् चेत् ऊ इत्येव जायते, गुणः भवति। मन् इति प्रत्ययस्य टेः लोपे सति म इति अवशिष्यते, ओम् इति सिद्ध्यति। ततः तत्र उक्तं चादि पाठाद् अव्ययत्वम् इति उज्ज्वलदत्तः तन्न तेषाम् असत्वार्थत्वात् वस्तुतस्तु स्वरादिपाठादव्ययम् अवतीति ओम् इति रूपं तत्र साधितम्। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। अवतेष्टिलोपश्च अवरक्षणादौ अस्मात् मन् प्रत्ययः, मन् प्रत्ययस्य टेर्लोपश्चेत्यर्थः। ननु टिलोपश्चेत्यत्र अस्मिन्नेव सूत्रे विधेयभूतस्य मन् प्रत्ययस्य उद्देश्यत्वं न स्यात्। अतः टिलोप इत्यत्र प्रकृतेरेव उद्देश्यत्वं स्यादित्यत आह अन्यथेति। प्रकृते टिलोपाङ्गीकारेत्यर्थः। डिदित्येव टेरिति टिलोपसम्भवादित्यर्थः। ज्वरत्वरेत्यूढाविति वकारस्य उधायाश्च स्थाने इत्यर्थः। तयोरिति अकारवकारस्थानिकयोरूढोरित्यर्थः। प्रत्येकम् ऊढ् इति पक्षाभिप्रायेण इदम् उधावकारयोः स्थाने एक एव ऊढ् इति मते तु न कापि प्रतिपत्तिः। अस्याव्ययत्वे साधकमाह चादिपाठादिति तन्नेति तन्मतं खण्डयति तेषाम् अर्थसत्वादिति तेषाम् असत्वार्थत्वादिति इति एतावत् पर्यन्तं व्याख्याभागञ्च वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे उणादिप्रकरणस्य प्रथमपादस्य दशमः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे अस्य उणादिप्रकरणस्य प्रथमस्य पादस्य
एकादशः पाठः आरब्धः भवति। तत्र इदानीम् अग्रे सूत्रं पठनीयं वर्तते। मूले व्याख्यायां च सूत्रं दृश्यते। ग्रसेराच इत्यस्ति। तत्र ग्रसेः इति पञ्चम्यन्तम् आ इति प्रथमान्तं, तत्र लुप्तप्रथमान्तमिति वक्तव्यं। विभक्तिलोपः जातः वर्तते। च इति अव्ययम्। सम्यक्। ततः प्रकृते तदेव अर्तिस्तु सुः इत्यादिसूत्रात् मन् इत्यनुवर्तते। सूत्रार्थः व्याख्यात्र उच्यमानः अस्ति। ग्रसु अदने अस्मात् मन् प्रत्ययः धातोः आकारश्चान्तादेशः खलु। ग्राम इति रूपं ग्रसु अदने। सम्यक्। तर्हि ग्रस् मन्, ग्रस् मन् नित् अस्ति खलु। आम्, वस्तुतः अवतेष्टिलोपश्च इत्यत्र सत्यं मन् इति प्रत्ययस्य म इति अवशिष्यते खलु। तत्र विद्यमानस्य अकारस्य लोपः वा न वा इति तत्र अवधेयं। यतः नित् अस्ति सः प्रत्ययः, न तु नकारान्तः इति तत्र द्रष्टव्यम्। अस्तु, तर्हि प्रकृते अपि नकारस्य इति संज्ञायां ग्रस् म इत्यवस्थायां सकारस्य आकारान्तादेशः गृ आ म सवर्णदीर्घः ग्राम इति रूपं तत्र सिद्धं भवति। विभक्तिकार्ये कृते ग्रामः इति सिद्ध्यति। सम्यक्। अधुना अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति। अविसिवि मूले पश्यामश्चेत् अविसिविसिषुषिभ्यः कित् शुषिभ्यः कित् पश्यामः। पदच्छेदेन ज्ञास्यते। अवि इति एकः धातुः अस्ति। अविसिवि अविसिवि सि शुषिभ्यः कित्। अस्तु, पञ्चम्यन्तमिदं पदं भवति। कित् इति प्रथमान्तं भवति। के धातवः सन्ति, केषाम् इतरेतरयोः द्वन्द्वः अस्ति। तद् व्याख्याता कथयन् अस्ति, पश्यन्तु। अवरक्षणादौ शिव अर्थात् शिव तन्तु सन्ताने अग्रे मूले अर्थात् मूले सूत्रे सिवि एतेन शिवतन्तु सन्ताने धातुः ग्राह्यः। तदनन्तरं सि इति अस्ति खलु। व्याख्याता कथयति शीयबन्धने। ततः शुषि अर्थात् शुषशोषणे। एते चत्वारः धातवः अत्र वर्तन्ते, एवं खलु। ततः कथयति एभ्यः मन् स्यात् स च कित्। तदेव मन् अर्तिसु इत्यादिसूत्रात् मनः अनुवर्तनम् आयाति इति। तत्र उदाहरणं पश्यामः। तत्र अवरक्षणादौ इत्युक्तं खलु। तस्मात् मन् प्रत्यये ऊमन्नगरम् इति उदाहरणं दत्तं वर्तते। तदेव कथयति व्याख्याता अबधातोर्मन् प्रत्ययः। वस्तुतः अव इति वक्तव्यं। वान्तः धातुः अयम्। अवधातोर्मन् प्रत्यये अव मन् ज्वरत्वरेत्यूढि ऊ मन्, एवं खलु। सवर्णदीर्घरूपं। गुणस्तु न भवति। यथा ओम् इत्यत्र जातः गुणः तद्वद् न भवति। कुतः? यतः तत्र किद्वद्भावः अतिदिष्टः वर्तते। अतः किङीति चैत्यस्य उपस्थित्य ऊठः ऊठरूपस्य ऊकारस्य गुणः भवति इति भावः। द्वितीयः धातुः सिवु। तत्र शिवु तन्तुसन्ताने सिव् इति अवशिष्यते। तत्र स्यूमो रश्मिः कथयति व्याख्या स्यूम इति कथयति शिवुधातोर्मन् प्रत्यये छ्योः षूडनुनासिके च इति वस्य ऊठि यणि रूपं बोध्यं। तर्हि शिव
वकारस्य ऊठ् जातः सी ऊ म यण स्यूम स्यूम कोऽर्थः रश्मिः सूर्यस्य किरणविशेषः भवति खलु तस्य नामान्तरम् अथ तस्य पर्यायशब्दान्तरं पर्यायशब्दः एषः भवति स्यूम इति। ततः सिमः इति अस्ति सि इति अस्ति खलु तत्र शीयबन्धने श्रोपदेशः अयमपि धातुः सि इति अवशिष्यते अतः सि अस्मात् मन् भवति सीम सीम अर्थः व्याख्याता कथयति शीयधातोः रूपं सर्वादिगणे पठितव्यं सेम सिम इति पठितमासीत् खलु सर्वार्थे भवति अयं शब्दः अत एव कथयति मूले सीमः सर्वः सीम इति शब्दस्य अर्थः सर्वः इति भवति। ततः अग्रे शुष इति धातुः अपि अस्ति खलु तत्र मूले कथयति शुष्मम् अग्निसमीरयोः कोशवाक्यं प्रायः इदं तर्हि शुषधातोः मन् प्रत्ययः कित् भवति अतः कित्वात् लघुः पदः गुणः अपि न भवति शुष्मः इत्येव भवति कोऽर्थः अग्निः अपि च समीरः इति द्वौ अर्थौ अत्र भवतः। ततः एतत् सूत्रगतः विशेषसम्पन्नः अधुना अग्रिमं सूत्रं पठामः। तत्र मूले इङ्गितं व्याख्यायाम् इङ्गितं करोति इषु युधीन्धि मूले सूत्रं पश्यामः इषु युधीन्धि दशिष्याधुसूभ्यो मक् अत्र इषु युधीन्धि दशिष्याधुसूभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति। मक् इति तु विधीयमानं प्रथमान्तमस्ति तर्हि के धातवः अत्र वर्तन्ते तान् अर्थसहितान् पठन्नस्ति ग्रन्थकारः सम्यक्। इषि इत्यनेन किं ग्राह्यम् इति चेत् कथयति इष हिंसादानेषु सम्यक् इत्येकः युधि इति अस्ति खलु इकानिर्दिष्टः सूत्रे युधसम्प्रहारे इति अपरः इन्धि इति अस्ति खलु व्याख्याता कथयति इन्धि दीप्तौ तदनन्तरं दसि इति अस्ति खलु व्याख्याता कथयति दसु उपक्षये ततः श्या इति उक्तं खलु मूले कथयति श्यैं गतौ अग्रे कथयति व्याख्याता धू इत्यनेन धूञ् कम्पने अग्रे सु इत्यनेन शूञ् प्राणिगर्भविमोचने येषां द्वन्द्वात् पञ्चमी एतानि पदानि अत्र भवन्ति इति भावः सम्यक् क्षन्तव्यम् एते धातवः अत्र भवन्ति इति भावः। ततः एकैकं धातुमादाय रूपाणि वदामः। इष धातोः मकी मक् कित् अस्ति रूपं दृश्यते इष्मः कामवसन्तयोः एवं खलु मक् कित् अस्ति इति कृत्वा इष धातोः गुणः न भवति लघुपदगुणः न भवति अतः इष् मक् इष्म विभक्तिकार्ये कृते इष्मः इति सिद्ध्यति सम्यक्। युधि इति अस्ति व्याख्याता मूले तत्र इतोपि उच्यमानमस्ति ईष् इति पाठे दीर्घादिः इति नाम यदि ईष् इति पाठे दीर्घः दृश्यते उणादिसूत्रे तदा तु ईष्मः इति प्रयोगः स्यात् परन्तु इष्मः इति एव अत्र उदाहृतं वर्तते। अस्तु युधि इति अस्ति अग्रे तस्य उदाहरणं प्रदत्तं युद्धमः अर्थः अपि उच्यमानः अस्ति मूले शरो योद्धा च शरः इति अर्थः भवति अपि च योद्धा इत्यपि अर्थः भवति एवं खलु। ततः इद्मः इन्धि इति अस्ति खलु ततः पूर्वं युध्मविषये व्याख्याता अपि कथयन्नस्ति युध्मो धनुषि संयोगे इति मेदिनी इद्मः समित् समितः नाम भवति किम् इद्मः तर्हि इन्धि धातोः मक् सम्यक्
उक्तः खलु तर्हि इन्धि दीप्तौ इति धातुः भवति। तर्हि प्रकृते अनिदितां हलोपधायाः इत्यनेन न लोपः भवति, यतः कितवर्गत्वमस्ति इति कृत्वा इद्म इद्म इति सिद्ध्यति। इद्म इद्म विभक्तिकार्यकृते इद्मः इति रूपं लभ्यते। ततः दसु दसु उपक्षये इति खलु दस्मो यजमानः इति। तर्हि दसधातोः मकि दस्मक् दस्म ककारस्य तु इतसंज्ञा भवति। अतः यजमानस्य इदं नामान्तरं भवति। दस्मो यजमानः सम्यक् व्याख्याता अपि कथयति। दस्मस्तु यजमाने स्यादपि चौरे हुताशने इति मेदिनी इति मेदिनीकोशे दृश्यते इति भावः। अग्रे कः धातुः? श्यैं गतौ एवं खलु श्यामः कथयति व्याख्या। श्याम इति त्रिषु श्यामो हरितकृष्णो श्याम स्याच्छारिकानिशा इत्यमरः। तर्हि श्यै इति धातोः मक् सम्यक् आदे च उपदेशेषित्यनेन आत्वं श्याम श्याम विभक्तिकार्ये कृते श्यामः इति सिद्ध्यति। एवं खलु। अग्रिमः धातुः अस्ति धूय कम्पने मकि धूमः इति प्रयोगः भवति। अन्तिमः धातुः वर्तते शून्यप्राणिगर्भविमोचने सूमः अन्तरिक्षं। सु इति अन्तरिक्षार्थः भवति सम्यक् इति अत्र कश्चन विशेषः भवति। अग्रे कथयति बाहुलकाद् ईर्मं व्रणः इत्यपि कथयति। तर्हि प्रकृते ईर्गतौ इति धातुः ग्राह्यः, तस्मात् मक् प्रत्ययः। ईर्म विभक्तिकार्ये कृते ईर्मम् इति जायते। कोऽर्थः तस्य? व्रणः इति अर्थः भवति इति उच्यते ग्रन्थकारेण। एतावान् विशेषः इषियुधिः इति सूत्रे भवति। अग्रिमं सूत्रमधुना पश्यामः। तत्र व्याख्याता इङ्गितं करोति युजि रुचि तिजां। मूले पश्यामश्चेत् युजि रुचि तिजां कुश्च इति प्रयोगः अस्ति। तत्र युजि रुचि तिजाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति पदं। कुः इति प्रथमान्तं च इति च तत्र अव्ययपदं भवति। ततः प्रकृते युज्यादीनां नाम युजिरुचि तिजाम् इत्येतस्य विग्रहं करोति व्याख्याता। रुजिर्योगे रुचदीप्तौ तिजनिशाने एते त्रयः अत्र धातवः सन्ति। येषां द्वन्द्वात् पञ्चमी सम्यक् इति भवति। येषां द्वन्द्वात् षष्ठी, पञ्चम्यर्थे षष्ठी एषा। कथयति एभ्यः मक् प्रत्ययः, तदेव गतसूत्रात् इषियुधिः इति सूत्रात् मक् इत्यनुवर्तते। मक् प्रत्ययः स्यात् अन्त्यस्य च कुत्वम् उक्तं खलु कुश्च। अतः तत्र धातोः अन्त्यः यः वर्तते चवर्गवर्णः तस्य कुत्वं भवति इति भावः। तद् उदाहरणेषु स्फुटीभविष्यति। मक् स्यात् अन्त्यस्य च कुत्वम् इति व्याख्याता अपि कथयन्नस्ति। अस्तु, उदाहरणानि पश्यामः। तर्हि प्रथमः धातुः अस्ति युज्। युज्र्योगे इति अर्थे पठितः। युज् मक् युज्म कुत्वात् जकारस्य गकारः युग्म विभक्तिकार्ये कृते युग्मम् इति सिद्ध्यति। एवमेव रुचि रुच् मक् कुत्वेन एतेनैव सूत्रेण कुत्वे सति युक्म विभक्तिकार्ये युक्मम्
तिज् मक् कुत्वेन गकारः तिग्मक् तिग्मकः म अवशिष्यते तिग्मम्। युग्मम् अर्थात् युगलं, रुक्मम् अर्थात् सुवर्णं, तिग्मम् अर्थात् तीक्ष्णं तीव्रम् इति वा इति अत्र अर्थः भवति। ततः अग्रिमं सूत्रं पश्यामः। हन्तेर्हि च इति अस्ति। हन्तेः इति तत्र पञ्चम्यन्तं भवति। हि इति प्रथमान्तं नाम लुप्तप्रथमान्तं भवति। च इति तु अव्ययं भवति। सम्यक्। इषु युधि इति सूत्रात् मक् इत्यनुवर्तते। व्याख्याता कथयति हन् हिंसागत्योः अस्मात् धातोर्मक् धातोः हिरादेशश्च हि इति प्रत्ययः नास्ति, अत्र आदेशः अस्ति लुप्तप्रथमाकं पदं तत् धातोः हि इति आदेशश्च भवति। हिमं तर्हि धातुक हन् मक् हन्म खलु धातोः हि इति आदेशः जातः हि म विभक्तिकार्ये कृते हिमम् इति सिद्ध्यति। सम्यक्। एतावानेव अत्र विशेषः भवति। अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं वर्तते भियः शुग्वा इति मूले व्याख्यायाञ्च दृश्यते। भियः इति पञ्चम्यन्तं भवति, शुक् इति प्रथमान्तं भवति, वा इति अव्ययपदं भवति। तत्र इषु युधि इत्यादि सूत्रात् मक् इत्यनुवर्तते। व्याख्याता कथयति ङिभि भये अस्मात् धातोर्मक् स्यात्। ङिभि भये तदनन्तरं पूर्णविरामः दृश्यते मम टीकायां, नापेक्षितः। साक्षात् मक् नाम ङिभि भये अस्मात् अथवा इति वा लेखितुं शक्यते अधिकाधिकम्। इत्यस्मात् अथवा अस्मात् धातोः मक् स्यात्, धातोः शुगागमश्च वा स्यात्। भीम इति धातोः शुगागमश्च स्यात्। तर्हि भियः शुग् वा, तर्हि भी धातोः मकि प्रत्यये परतः भीम भीम मकः कित्वात् गुणः न भवति। भीमः विभक्तिकार्ये कृते विभीमः इति रूपं सिद्धं भवति। सम्यक्। ततः पक्षे यस्मिन् पक्षे शुगागमः भवति तत्र भीष्मः इति प्रयोगः भवति। तदेव व्याख्याता कथयन्नस्ति शुगभावे रूपं भीष्म इति शुगिरूपं शुगागमे सति तु भीष्मः इत्येव भवति इति भावः। सम्यक्। इति प्रथमं धातुं पुरस्कृत्य न सूत्रे तत्र नैव भियः शुग्वा इत्यत्र एकः एव धातुः खलु। तर्हि एतत् सूत्रगतः विशेषसम्पन्नः। अग्रिमं सूत्रं पश्यामः। अग्रे दृश्यते धर्मः। धर्मः इति न घर्मः इति अस्ति। सूत्रे एकमेव पदं भवति, प्रथमविभक्तेः एकवचनान्तं। तत्र मूले कथयति घृधातोर् मग् गुणश्च निपात्यते। घृधातुः अस्ति, तस्मात् मक् इति प्रत्ययः गुणः च निपात्यते। व्याख्याता कथयति मखि घर्म इति निपात्यते इत्यर्थः। प्रवृत्तिप्रत्ययविभागेन दर्शयति घृधातोर्मगिति। मूले उक्तं खलु, मूले तदेव घृधातोः मग् गुणश्च निपात्यते। कथयति घृक्षरणदीप्त्योः इत्यस्मादिति भावः। मकः कित्वेन किञ्च इति निषेधादाः गुणश्च इति नाम गुणस्य अत्र निपातनं क्रियते इति भावः। तर्हि कः शब्दः घर्मः इत्येव भवति। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं वयं पश्यामः। तत्र यथा गतसूत्रे
साक्षात् निपातनेन शब्दः साधितः तद्वद् अग्रिमसूत्रे अपि शब्दस्य सिद्धिः उच्यमाना वर्तते। सूत्रम् एवं भवति। ग्रीष्मः इति अस्ति सूत्रम्। प्रथममेव पदम् अस्ति, एकमेव पदं भवति। व्याख्याता कथयति ग्रसतेर्निपातोऽयं कथयति ग्रसु अदने अस्मात् मकि निपातः अयम् उपधायाम् ईत्वं निपात्यते इति भावः। उपधायाः ईत्वं निपात्यते इति भावः। तर्हि तत्र ग्रस् अद् ईत्वं ग्रीस् अद् षत्वं ग्रीष् म अद् इति न मक् मक् ग्रस् मक् ग्रस् म ग्रीष्म षत्वं ग्रीष्म ऋतुविशेषः उच्यते खलु, उष्णकालविशेषः। सम्यक्। अग्रिमं सूत्रम् प्रथेः शिवन् सम्प्रसारणं च इति अस्ति। तत्र प्रथेः इति पञ्चम्यन्तं, शिवन् इति प्रथमान्तं, सम्प्रसारणम् इति प्रथमान्तं, च इति अव्ययं भवति। तत्र सूत्रार्थः उच्यते व्याख्यात्र प्रथप्रख्याने अस्मात् धातोः शिवन् प्रत्ययः धातोः सम्प्रसारणं च इत्यर्थः। शिवनः शित्वात् नीष्। किम् उदाह्रियते? पृथिवी इति। तत्र प्रथ् शीवन् षित् भवति, ईव इति अवशिष्यते। प्रथ् ईव सम्प्रसारणं पूर्वरूपं पृथ ईव पृथीव षित्वात् षिद्गौरादिभ्यश्च नीष् पृथिवी। सम्यक्। शवन् इत्येके प्रथधातोः शवन् प्रत्ययः इत्यर्थः। तथात्वे तु पृथवी इति रूपं, यतः उभयथापि प्रयोगः दृश्यते खलु। सम्यक्। व्याख्याता कथयति पृथिवी पृथवी पृथ्वी इत्यमरः पृथ्वी इत्यपि अस्ति एकः। मूले कथयति पृथवी पृथिवी पृथ्वी इति शब्दार्णवः। पृथ्वी इति एतस्य विषये तु न उक्तं, तद् पृथुशब्दात् वक्तव्यं, व्यवस्था द्रष्टव्या तत्र। ओतो गुणवचनात् इति वा मृद्वी इत्यादिकं यथा भवति तद्वत्। अस्तु, कदाचित् अग्रे आगच्छेत्, द्रष्टव्यम्। अस्तु। ततः अग्रिमं सूत्रम् अधुना पश्यामः। व्याख्याता इङ्गितं करोति अशूपृषिलटि। मूले पश्यामश्चेत् सूत्रं भवति अशूपृषिलटि कणिखटि विषिभ्यः क्वन् इति। तर्हि तत्र अशू पृषिलटि कणिखटि विषिभ्यः इति पञ्चम्यन्तं क्वन् इति प्रथमान्तं भवति। विग्रहं दर्शयति व्याख्यातः अर्थसहितं धातुम् उक्त्वा, अर्थसहितान् धातून् उक्त्वा। अशूव्याप्तौ पृषि अर्थात् पृषस्नेहनादौ, लटि अर्थात् लटबाल्ये पूर्वं पठितः धातुः, कणि अर्थात् निमीलने, खटि अर्थात् खटिकाङ्क्षायां, विषि अर्थात् विषप्रवेशने, येषां द्वन्द्वात् सप्तमी, एभ्यः क्वन् स्यात्। सम्यक्। क्वनः वन् अवशिष्यते, कित् अस्ति सः नकारश्च क्वनः व एव अवशिष्यते, वकाराकारसङ्घातरूपः शब्दः अवशिष्यते। नकारस्य इति संज्ञा, ककारस्यापि संज्ञा। अश्व विभक्तिकार्ये कृते अश्वः इति सिद्ध्यति। व्याख्याता कृते घोटके वीतितुरगतुरङ्गाश्वतुरङ्गमाः इति पर्यायशब्दाः भवन्ति।
सम्यक्। पुरुष स्नेहनादौ इति धातुः खलु, तत्र उदाह्रियते। आम्, पृष्वः स्यात् ऋतुसूर्ययोः इति व्याख्याता तु प्रश्व इति कथयति। प्रायः लेखनदोषः जातः वा इति। पृषधातोः रूपं पृष्व। वस्तुतः व्याख्यायामपि पृष्व इत्येव वक्तव्यं, प्रश्व इति तु नास्ति, एवं खलु इति क्षन्तव्यः इति अत्र विशेषः भवति। सम्यक्। पुरुषधातुः रूपम्। अस्तु, अग्रे पृष्वा जलकणिफा इत्यपि कथयति इति तस्य अर्थान्तरमुच्यमानं वर्तते। जलस्य कणिफा इति नास्ति, कणिका इत्येव भवेत्। लेखनदोषः अयमपि भाति, फा इति नास्ति। यथा पाठान्तरं पश्यामः चेत् तत्र कणिका इति दृश्यते। अस्तु, तत् कणिका चेत् तर्हि तत्तु स्पष्टमेव। अग्रे लट्वा पक्षिभेदः फलं च। लट् धातुः क्वन् व अवशिष्यते। लट्वा, सम्यक्। लट्व अदन्तलक्षणे टापि सति लट्वा इति जायते, व्याख्याता इति। झल्लरी चर्चरी पारी होरा लट्वा च सिद्मला इत्यमरः। लट्वा करञ्जभेदे स्यात् फले वाद्ये खगान्तरे इति विश्वः। कोशस्य अपि उदाहरणं ददाति। अग्रे कणधातोः कणनिमीलिने इति खलु, कण्वं पापम् इति। कण्वशब्दः अष्टाध्यायीसूत्रेऽपि आगतः आसीत् खलु। कण्वमेघेभ्यः करणे एवं किमपि आसीत् किल। अस्तु, तर्हि कणधातोः क्वनि कण्व, व्याख्याता कथयति कण्वं पापे मुनौ पुंसि। मुनिः अपि कश्चन वर्तते इति। अमरः नैव इति मेदिनी। सम्यक्। खटधातोः व्याख्याता मूले कथयति बाहुलकादित्वे किण्वम् अपि, किण्वम् इत्यपि भवति, इत्थं भवति बाहुलकात्। सम्यक्। खटधातोः क्वनि खट्वा इति भवति। सम्यक्। खटिकाङ्क्षायाम् इति उक्तं खलु। अतः खट् क्वन् खट्व खट्व अदन्तलक्षणेटापि खट्वा इति सिद्ध्यति। व्याख्याता शयनं मञ्चपर्यङ्काः खट्वया समाः इत्यमरः। विश्वम् अन्तिमः धातुः विश् अस्ति, तस्मात् विषप्रवेशने इति भवति खलु धातुः, तस्मात् क्वनि विश्व विभक्तिकार्ये विश्वम् इति सिद्ध्यति। व्याख्याता कथयति आदित्या विश्ववसवः इत्यमरः। अमरे एवं पर्यायशब्दाः दृश्यन्ते इति भावः। विश्वा ह्यति विषायां स्त्रीजगति स्यान्नपुंसकमिति मेदिनी इति अत्रत्यः भवति विशेषः। एतत् सूत्रगतः विशेषः। अग्रिमं सूत्रम् अधुना पठामः। इण्षीभ्यां वन् इत्यस्ति। तत्र इण च शीश्च इण्षी, ताभ्याम् इण्षीभ्यां वन् इति प्रथमान्तं। व्याख्याता कथयति इणगतौ शीं स्वप्ने आभ्यां वन् प्रत्ययः स्यात्। सम्यक्। एवो गन्ता, पश्यन्तु, एवः इति प्रयोगः साध्यते। तत्र इण इति धातोः वन् प्रत्ययः गुणः एव, एव विभक्तिकार्ये एवः वन् इणशीभ्यां वन् इत्यनेन। अर्थः कः? गन्ता यः गमनं करोति सः एवः भवति। तर्हि एव इति अव्ययम् एतावता श्रुतम् अस्माभिः खलु, परन्तु इदं तु पदं
भवति। एवः एवौ एवः रामशब्दवत् रूपाणि भवन्ति अत्र। नाम वन् प्रत्ययान्तम् इदं प्रातिपदिकं भवति इति भावः। तत्र मूले कथयति ये च एवा मरुतः इति क्वचित् दृष्टं प्रयोगं प्रस्तौति ग्रन्थकारः। असत्त्वे निपातोऽयम् एवम् असत्त्वार्थे अस्य निपातत्वमपि वर्तते। तदेव अव्ययम् एवकारः इति उच्यते निश्चयार्थे। तत् असत्त्वं चेत् द्रव्यार्थत्वं चेत् तर्हि तु अस्य निपातत्वं भवति इति भावः। अग्रे कथयति शेवन् लाञ्छनं पुंसां शीङ् धातोः रूपम् इण शीभ्याम् इत्युक्तं खलु। शी वन् गुणः शेव शेव विभक्तिकारे शेवम् अर्थः कः? तद् पुंसां नाम पुरुषाणां लाञ्छनं तत् शेवम् इत्युच्यते। शेवं मित्राय वरुणाय इति वाङ्मये उदाहरणं यद् वर्तते तदपि दर्शितवान् ग्रन्थकारः इति एतावान् विशेषः अत्र भवति। अग्रिमं सूत्रम् अधुना पठामः। इदमग्रे वन् प्रत्ययान्ताः अग्रिमसूत्रेण केचन शब्दाः निपात्यमानाः सन्ति। व्याख्याता इङ्गितं करोति सूत्रं प्रति सर्वनिघ्रिष्वरिष्व मूले पश्यामश्चेत् सर्वनिघ्रिष्वरिष्वलश्वशिवपद्वप्रह्वेष्वा अतन्त्रे इत्यस्ति। तर्हि अत्र प्रथमं पदं भवति सर्वनिघ्रिष्वरिष्वलश्वशिवपद्वप्रह्वेष्वाः प्रथमविभक्ते बहुवचनान्त अतन्त्रे न तन्त्रम् अतन्त्रं तस्मिन् अतन्त्रे। तन्त्रशब्देन अत्र कर्तृर्थः स्वीक्रियते। अकर्तरि तद् कथयिष्यति व्याख्यातः। तत्र मूले कथयन्नपि अस्ति। अस्तु आदौ व्याख्यातारमेव पश्यामः। सृगतौ घृषु सङ्घर्षे ऋषहिंसायां लशहिंसायां शीं स्वप्ने पदगतौ ह्वें स्पर्धायां शब्दे च ईशगत्यादिषु। अत्र तन्त्रशब्दः कर्तृवाचकः एवं खलु। अतन्त्रे कर्तरीत्यर्थः अतन्त्रे अकर्तरीत्यर्थः। वस्तुतः उणादयः प्रत्ययाः कर्तरि भवन्ति खलु, अतः कृत्वम् एतेषां भवति, परन्तु प्रकृते अकर्तरि निपात्यन्ते नाम कर्तृभिन्नार्थे निपात्यन्ते इति भावः। मूले उक्तं खलु अकर्तर्येते निपात्यन्ते। वन् प्रत्ययान्ततया इति शेषः वन् प्रत्यये गुणे च सर्वमिति रूपम्। श्रुतम् अनेन विश्वमिति सर्वं। सम्यक्। सृधातोः वनि गुणः भवति सर्व विभक्तिकारे सर्वम् इति भवति। अग्रिमशब्दः कः? तत्र निघृष्वः तद्विषये कथयति। निघृष्व इति मूले पश्यन्तु निपूर्वात् घृषेर्गुणाभावोऽपि निपात्यते इत्यर्थः। कः धातुः सूचितः अस्ति व्याख्यातः घृषु सङ्घर्षे निघृष्यते अनेन निघृष्वः खुरः एवं खलु। श्रुतम् अनेन इति सर्वं तत्र करणार्थः स्वीक्रियते। एवं निघृष्यते अनेन इति निघृष्वः खुरः तत्रापि करणार्थः एव स्वीक्रियते। तर्हि प्रकृते व्याख्यातापि कथयन्नस्ति नीपूर्वात् घृषधातोर्वन् प्रत्यये गुणाभावोऽपि निपात्यते इति अर्थः। अतः निघृष्वः खुरः इति भावः। अग्रिमः धातुः ऋष हिंसार्थकः एवं खलु। ऋष्व इति शब्दः निपातितः दृश्यते खलु। तत्र मूले कथयति ऋष्वो हिंस्रः। तर्हि ऋषधातोः वन् प्रत्ययान्तः अयं शब्दः। तदेव व्याख्यातः कथयति अत्रापि गुणाभावः निपातनात् लिष्व इत्यत्र व्युत्पत्तिमाह।
अत्रापि गुणाभावो निपातनात् इत्यत्र पूर्णविरामः अपेक्षितः वा इति भाति। ऋष्वो हिंस्रः इति सम्यक्। निपातनात् इति अस्तु। अग्रे लश्व इति अस्ति खलु, तत्र कः धातुः? लशहिंसायाम् अर्थः नैव, अर्थः भिन्नः। धातुः हिंसार्थकः एव यद्यपि व्याख्यात्रा उक्तः लशहिंसायां, परन्तु तत्र वनि सति लश्व अर्थः कः? नर्तकः इति अस्ति खलु। सम्यक्। लिश्व इत्यन्ये व्याख्याता कथयति लिश्व इत्यत्र व्युत्पत्तिमानः उपधाया इत्थमिति। तत्र उपधायाः इत्थम् अपि नाम उपधायाः इत्थमपि भवति इति केचन अन्ये जनाः अत्र कथयन्ति। अग्रे शिव इत्यपि अस्ति खलु। शिव इति मूले पश्यन्तु। क्षेते अस्मिन् सर्वमिति शिवः शम्भुः। तर्हि प्रकृते धातुः कः? शीङ् स्वप्ने प्रत्ययः कथयति शम्भुः पर्व मूले व्याख्यायां कथयति शम्भुः शर्वः शिवस्थाणुः इत्यमरः। नाम प्रकृते ह्रस्वाः अपि निपात्यते, क्वन्तु अस्ति एव शिवः। शीङो ह्रस्वत्वं चेति मूले साक्षात् उक्तम्। एवं खलु। पद्व इति अस्ति अग्रे, तत्र धातुः कः? पदगत्यर्थकः, तस्मात् वनि पद्वः कोऽर्थः? रथः भूलोकश्च, रथस्यापि शब्दान्तरमिदं भवति। भूलोकस्य कृतेपि पद्व इति शब्दः प्रयुज्यते। अग्रे किमस्ति? प्रह्व मूले कथयति प्रहूयते इति प्रह्वः, व्याख्याता कथयति प्रह्व इत्यत्र वन्प्रत्ययरूपमाह ह्वेय इति। तत्र ह्वेय स्पर्धायां शब्दे च इति अस्ति खलु। व्याख्या मूले कथयति ह्वेयः आकारवकारलोपः। नाम आदेश उपदेशेन आत्वं भवति खलु, पर उपसर्गपूर्वकात् ह्वे धातोः क्वन् आत्वं भवति, तस्य लोपः अकारवकारलोपः, वकारस्यापि लोपः। प्रह् प्रत्ययस्य व इति श्रूयते, प्रह्वः। सम्यक्। प्रहूयते इति प्रह्वः, व्याख्याता कथयति वनोवकारस्य लोपः, धातोः अकारस्य लोपश्च निपात्यते इत्यर्थः। ओहो, तथा वा? परन्तु मूले किमुक्तं? ह्वेयः आकारवकारलोपः। तथा नास्ति। मूले तु ह्वेय धातोरेव आकारस्यापि वकारस्यापि लोपः उच्यते। प्रत्ययस्य वनः वकारस्य लोपः इति तु मूले न उक्तम् अस्ति, अतः भेदः दृश्यते तत्र व्याख्यायां मूले च। अस्तु, तत्र प्रह्व इति जातं खलु। जहादेरालोपो वा, व्याख्याता कथयति धात्वन्तरं प्रकृतिं दर्शयति। जहातेरिति ओहात्यागे इत्यस्मात् इत्यर्थः। वन् प्रत्यये आकारलोपः निपात्यते इत्यर्थः। क्व? प्रह्व इत्यत्रैव इति भावः। ओहात्यागे इति धातुं स्वीकृत्यापि प्रकृते प्रह्व इति शब्दस्य रूपसिद्धिः कर्तुं शक्यते इति भावः। सम्यक्। यस्य आह्वानं क्रियते सः प्रह्वः भवति। उक्तं खलु प्रहूयते इति प्रह्वः। ततः अग्रे ईशेर्वन् इति अस्ति खलु। नाम अग्रिमः धातुः तत्र ईशगत्यादिषु ईश्वः इति साधनीयं खलु। अन्तिमः शब्दः यः सूत्रे निपातितः अस्ति, तत्र किं किं निपातितमिति साधनीयं खलु। अतः ईशेर्वन् नाम ईश धातोः ईशगत्यादिषु अर्थेषु भवति खलु। वनिति ईश्वः कः अर्थः? आचार्यः। ईश्वः इत्यन्ये केचन अत्र ह्रस्वम् इकारमपि पठन्ति। ईश्वः आचार्यार्थे एवं खलु।
ततः अतन्त्रे किम् इति दलकृत्यमपि कथयन् अस्ति। सर्ता सारकः अत्र कर्तर्थश्चेत् तर्हि तु सृधातोः त्रिचि सर्ता नाम त्रिच् वा णुल् वा भवेत्। सर्ता इति वा भवेत्, सारकः इति वा भवेत्। सर्वम् इति तु न भवति। सम्यक्, सर्वमिति तु अकर्तृर्थे एव भवति इति भावः। एवं खलु। अग्रे कथयति बाहुलकाध्रसतेः इत्यपि अस्ति। ह्रसशब्दे इति धातुः वर्तते, तस्मात् धातोः अपि वन् प्रत्ययान्तः ह्रस्वः इति शब्दः द्रष्टव्यः। अस्मिन् विषये व्याख्यात्रा तु न किमपि उक्तं, यतः विषयः स्पष्टः एव अस्ति इति कृत्वा। समीचीनं। ततः अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति शेवयह्वजिह्वा इति। मूले पश्यामः चेत् सूत्रमेवं भवति शेवयह्वजिह्वा ग्रीवाप्वामीवाः इत्यस्ति। सम्यक्। एतेपि केचन शब्दाः वन् प्रत्ययान्ताः निपात्यन्ते। सम्यक्। तत्र विग्रहः द्रष्टव्यः। तत्र आदौ नाम सूत्रे एकमेव पदं भवति, प्रथमं बहुवचनान्तमिदं भवति। व्याख्याता च कथयन् अस्ति एते वन् प्रत्ययान्ताः निपात्यन्ते इत्यर्थः। एते के सन्ति? शेवश्च, यह्वश्च, जिह्वा च, ग्रीवा च, आप्वा च, मीवा च, पञ्च सन्ति एते वन् प्रत्ययान्ताः निपात्यन्ते। तर्हि सर्वादुकः वर्तते शेव इति अस्ति। व्याख्याता कथयति ननु इण्षीभ्यामिति सूत्रेणैव शेव इति रूपे सिद्धे। एवं खलु। इण्षीभ्याम् इत्यत्र अस्माभिः शेव इति रूपं साधितं खलु। किमर्थम् इदमित्यतः अन्तोदात्तार्थमिति मूले उक्तं खलु। शेव इति अन्तोदात्तार्थं, तच्च वन् प्रत्ययान्तदैव लभ्यते इति कथयति। इणशीभ्याम् इत्यत्रापि वन् एव अस्ति, परन्तु तत्र निपातनसामर्थ्यात् अन्तोदात्तत्वम् इति वक्तव्यम् इति भाति। तदेव कथयति अग्रे शीङ् स्वपने इत्यस्मात् वन् प्रत्यये रूपं किं शेव इति गुणः भवति तावदेव। अर्थस्तु पूर्वम् उक्तः, स्वरे भेदः भवति। सम्यक्। यह्व इत्यपि अस्ति खलु। तत्र कथयति व्याख्याता मूले तु उक्तं यान्त्यनेन यह्वः। व्याख्याता कथयति या प्रापणे इत्यस्मात् वन् प्रत्यये तत्सन्नियोगेन, या व इति जातं खलु, तत्सन्नियोगेन प्रकृतेर्हुगागमे या हृ वन् ह्रस्वे च, प्रकृते ह्रस्वोऽपि क्रियते, यह्व इति रूपं खलु। यद्वा तद् मूलेपि उक्तं ह्रस्वो हुगागमः, हुगागमश्च। ह्रस्वो एतदनन्तरं तत्र स्पेस् कर्तव्यं, नाम किञ्चित् असंहिता कर्तव्या। ह्रस्वो अर्थात् ह्रस्वः, उगागमश्च। सम्यक्। ततः अस्तु, यद्वा इति व्याख्याता कथयति यजधातोर्वन् प्रत्यये जकारस्य हकारश्च निपात्यते। एवं खलु। यह्व इत्यपि शक्यते इति भावः। सम्यक्। जिह्वा, लिहन्त्यनया जिह्वा इति उक्तं खलु मूले। कथयति जिह्वा शब्दं साधयति लिहन्त्यनयेति। लिह आस्वादने इत्यस्मात् वन्, लकारस्य जकारः, जिह् धातुः कः? लिह एवं खलु। जिह् इति जातः। जकारः गुणाभावश्च निपात्यते इत्यर्थः। अतः जिह्व अदन्तलक्षणटापे सति जिह्वा इति भवति। अग्रे कथयति यद्वा जिजये इत्यस्मात् वन् प्रत्यये जि वन् हुगागमश्च जिह्व निपात्यते इति व्याख्येयं। जिह्व अदन्तलक्षणटापि जिह्वा इति सिद्ध्यति। तृतीयशब्दः अस्ति सूत्रे ग्रीवा। तत्र कथयति गिरन्त्यनेन, मूले उक्तं खलु
तत्र लकारस्य जः गुणाभावश्च इति जिह्वाविषये अग्रे उक्तं खलु मूले गिरन्त्यनया ग्रीवा गृनिगरणे अस्मात् वन् प्रत्यये गृ व ईडागमः निपात्यते इति इत्यर्थः। स च आम् ईडागमः वनः खलु, तर्हि किं जातं गृ ईव यणादेशः रुवर्णस्य स्थाने रेफः गृ इव ग्रीव अदन्तलक्षणेटापि ग्रीवा इति भवति। तदेव मूले उक्तं खलु ईडागमश्च। सम्यक्। अन्तिमः नैव चतुर्थशब्दः अस्ति आप्वा इति। ग्रीवा आप्वा व्याख्याता कथयति आप्लुव्याप्तौ इत्यस्मात् प्रत्ययेन वन् प्रत्यये आप्व इति भवति। ततः अदन्तलक्षणेटापि आप्वा इति रूपं भवति। आप्नोति आप्वा वायुः कोऽर्थः वायुः इति अर्थः भवति। मी वा उदरकृमिः इत्युच्यते खलु। उदरे उत्पद्यमानः कश्चन कीटविशेषः वायुरित्यन्येत्यपि उक्तमस्ति। तत्र व्याख्याता कथयति मीयहिंसायाम् इत्यस्मात् रूपं नाम क्वन् प्रत्यये इदं रूपं भवति इति भावः। अतः मी वा अदन्तलक्षणेटापि मी वा इति रूपं सिद्धं भवति इति भावः। सम्यक्। अग्रिमं सूत्रं पश्यामः। मूले व्याख्यानं च सूत्रं दृश्यते। कृ गृ शृ दृभ्यो वः इति अस्ति। प्रथमं पदं पञ्चम्यन्तं द्वितीयं प्रथमान्तं। तत्र कथयति व्याख्याता कृ विक्षेपे गृ निगरणे श्रु हिंसायां दृ विदारणे येषां द्वन्द्वात् पञ्चमी वः इति प्रत्ययः भवति इति भावः। कर्व इति कर्वः कामः आखुश्च कृ धातोः रूपं। तर्हि कृ वा गुणः कर्वः गृ धातोः वनि व प्रत्यये गर्वः गुणः भवति तावदेव। गर्व इति व्याख्याता कथयति गर्वोऽभिमानोऽहङ्कारः इत्यमरः। अग्रे शर्वः श्रु धातोः व प्रत्यये गुणे शर्व ईश्वरः शर्व ईशानः इत्यमरः। ईश्वरस्य नामान्तरं भवति ईशान देशविशेषस्यापि नाम भवति। सम्यक्। दिग्विशेषस्य वा अस्तु। दर्वः दृधातोः वनि वप्रत्यये दर्वः राक्षसः व्याख्याता कथयति दृधातोः रूपं। सम्यक् इति अयम् अत्र विशेषः भवति। अग्रिमं सूत्रं भवति कनिन् युवृषि तक्षिराजि धन्विद्युप्रतिदिवः इति। अत्र कनिन् इति प्रथमान्तं पदं भवति। ततः युवृषि तक्षि जि धन्विद्युप्रतिदिवः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। अत्र समाहारद्वन्द्वः भवति। केषां समाहारः भवति इति व्याख्याता कथयति युमिश्रणे वृषुसेचने तक्षूतनूकरणे राजृदीप्तौ धन्विगतौ द्यु अभिगमने दिवुक्रीडादौ येषां समाहारद्वन्द्वात् पञ्चमी सप्तधातवः सन्ति। एभ्यः कनिन् प्रत्ययः स्यात्। यु धातोः कनिनः किम् अवशिष्यते अन् इति अवशिष्यते। एवं खलु। तर्हि यु धातोः तत्र कनिनि अन् इति अवशिष्यते। यौति इति युवा युव अन् अचिष्णुधातुभ्यां उवनादेशः भवति। युव अन् युवन् इति भवति। युवा युवानो युवानः इति राजानो राजानः इतिवत् रूपसिद्धिः अस्माभिः पूर्वं पठिता वर्तते। व्याख्याता कथयति युवेति बालस्तु स्यान्माणवको वयस्थस्तरुणो युवा इत्यमरः। युवा स्यात् तरुणे श्रेष्ठे निसर्गबलशालिनी इति मेदिनी। सम्यक्। एवमेव वृषुसेचने एतस्मात् वृषा कः अर्थः इन्द्रः। कः प्रत्ययः कनिन् तस्य किम् अवशिष्यते अन् वृषन् वृषा वृषाणो वृषाणः इत्यादीनि रूपाणि अत्र भवन्ति। वृषा इति प्रथमविभक्तेः एकवचने नान्तानि रूपाणि अत्र सर्वाणि अपि सिद्ध्यन्ति। सम्यक्। व्याख्याता कथयति वृषधातोः कनिन् प्रत्ययः चित्रोपचित्रा न्यग्रोधी द्रवन्ती शम्बरी वृषा इत्यमरः। ततः अग्रे धातु तक्षूतनुकरणे कनिन् प्रत्यये तक्षन् इति शब्दः भवति। तक्षा इति तक्षाणः व्याख्याता कथयति तक्षूतनुकरणे इत्यस्मात् कनिन् प्रत्ययः तक्षा तु वर्धकिस्त्वष्टा रथकारस्तु काष्ठत्तट् इत्यमरः नाम कोशः उदाहृतः। ततः राजृदीप्तौ इति धातोः
कनिनि राजन् इति शब्दः भवति। सः साधितः अस्ति राजा राजानो राजानः इति अग्रे कथयति। राजा प्रभुः नृपे चन्द्रे यक्षे क्षत्रियशक्रयोः इत्यमरः। ततः धन्वा मरुः। सम्यक्। तत्र धन्वि गतौ इति धातुः अस्ति खलु, ततः कनिन् इति भवति। धन्वन् इति शब्दः जायते, अतः धन्वा धन्वानो धन्वानः इत्यादयः प्रयोगः भवति। व्याख्याता कथयति समानौ मरुधन्वानौ इत्यमरः। मर्वर्थे एतद् प्रयुज्यते इति भावः। धन्वः शरासनम् नाम धन्वन् इत्येतस्य नपुंसके धन्व इति धन्वधन्वनि धन्वानि इति इमानि रूपाणि अत्र ज्ञातव्यानि इति भावः। पुल्लिङ्गे तु धन्वा धन्वानो धन्वानः इति इमानि रूपाणि भवन्ति। ततः अग्रे धातुः पठितः द्यु। द्यु अभिगमे, तस्य रूपं द्युवा कनिन् प्रत्यये। तत्र द्यु अन् उमगादेशः द्युवन् इति भवति। अतः द्युवा सूर्यः, द्युवा द्युवानो द्युवानः इत्यादीनि रूपाणि भवन्ति। ततः प्रति दिव इति अस्ति खलु अन्ते, नाम प्रति उपसर्गपूर्वक दिवधातुः भवति। तत्र व्याख्याता कथयति दिवक्रीडादौ येषां समाहारात् न क्षन्तव्यः। अत्र व्याख्याता किमपि न कथयति, मूले कथयति प्रतिदीव्यन्ति अस्मिन् इति प्रतिदिवा दिवसः। दिवसः इत्येतस्य नाम भवति प्रतिदिवा प्रतिदिवानो प्रतिदिवानः प्रतिदीवुनः इति वा प्रायः द्वितीया बहुवचने। पूर्वं पठितमस्ति, शब्दाधिकारेणपि शब्दः पठितः अस्ति, अतः अयञ्च अत्र प्रयोगः भवति। सम्यक्। एतावांश्च विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च उणादिप्रकरणस्यास्य प्रथमपादस्य एष एकादशः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः।